भेषज षण्मास्तुद्विपदे सञ्जदुष्पदे ओम शांति शांति शांतिः पवमानः सुवर्जनः पवित्रेण विचर्षणिः पुनातुमा पुनन्तुमादेव जनाः पुनन्तुमनवोधिया आयवः जातवेदः पवित्रवधू पवित्रेण पुनाहिमा शुक्रेण देवदीप्यतु भेषज षण्मास्तुद्विपदे सञ्जदुष्पदे ओम शांति शांति शांतिः पवमानः सुवर्जनः पवित्रेण विचर्षणिः पुनातुमा पुनन्तुमादेव जनाः पुनन्तुमनवोधिया आयवः जातवेदः पवित्रवधू पवित्रेण पुनाहिमा शुक्रेण देवदीप्यतु भेषज षण्मास्तुद्विपदे सञ्जदुष्पदे ओम शांति शांति शांतिः पवमानः सुवर्जनः पवित्रेण विचर्षणिः पुनातुमा पुनन्तुमादेव जनाः पुनन्तुमनवोधिया आयवः जातवेदः पवित्रवधू पवित्रेण पुनाहिमा शुक्रेण देवदीप्यतु भेषज षण्मास्तुद्विपदे सञ्जदुष्पदे ओम शांति शांति शांतिः पवमानः सुवर्जनः पवित्रेण विचर्षणिः पुनातुमा पुनन्तुमादेव जनाः पुनन्तुमनवोधिया आयवः जातवेदः पवित्रवधू पवित्रेण पुनाहिमा शुक्रेण देवदीप्यतु भेषज षण्मास्तुद्विपदे सञ्जदुष्पदे ओम शांति शांति शांतिः पवमानः सुवर्जनः पवित्रेण विचर्षणिः पुनातुमा पुनन्तुमादेव जनाः पुनन्तुमनवोधिया आयवः जातवेदः पवित्रवधू पवित्रेण पुनाहिमा शुक्रेण देवदीप्यतु भेषज षण्मास्तुद्विपदे सञ्जदुष्पदे ओम शांति शांति शांतिः पवमानः सुवर्जनः पवित्रेण विचर्षणिः पुनातुमा पुनन्तुमादेव जनाः पुनन्तुमनवोधिया आयवः जातवेदः पवित्रवधू पवित्रेण पुनाहिमा शुक्रेण देवदीप्यतु भेषज